शालायाः बालिकाभिः सप्तमकक्षायाः पाठ्यपुस्तके प्रथमे सत्रे पाठमेकमस्ति मेघो वर्षति तस्य प्रस्तुतीकरणं क्रियते अधुना। मेघो वर्षति प्रवहति नीरं मेघो वर्षति प्रवहति नीरं वरसाद वरसे छे पाणी वहे छे तुष्यति कृषकः गच्छति गोष्ठं तुष्यति कृषकः गच्छति गोष्ठं ખેડૂત સંતુષ્ટ થાય છે પશુને બાંધવાના વાડામાં જાય છે નયતિ ચ વૃષભં હરમપી વહતિ નયતિ ચ વૃષભં હરમપી વહતિ